श्रीरुद्राय नमः। पातालभोगेश्वराय नमः। भूर्भुवस्सुवराप ॐ तये नमो नमः। अलङ्करणार्थाक्षतैः पुष्पैः पूजया। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। विघ्नराजाय नमः। अङ्गनाधिपाय नमः। ॐ धूमकेतवे नमः। अङ्गनाध्यक्षाय नमः। फालचन्द्राय नमः। ॐ गजाननाय नमः। वक्रतुण्डाय नमः। शूर्पकर्णाय नमः। ॐ हेरम्बाय नमः। स्कन्दपूर्वजाय नमः। सर्वसिद्धिप्रदायकाय नमः। चरणारविन्दार्पितमस्तुनेन यजमानस्य वाञ्छितमनोरथप्रसिद्धिरस्तु। यजमान श्रीरुद्राय नमः। पातालनभस्थलाकभवन ब्रह्माण्डमाविस्फुरच्छ्योतिस्फाटिकलिङ्गमौलिकसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतलोकमीशमुनिसमुद्रानुवातां जपन्ध्याये दीक्षते धृतिपदं विप्रभिषिञ्चेच्छिवं ब्रह्माण्डव्याप्तदेहा भसते मरुचा भासमाना भजङ्गैः कण्ठे कालाः कवर्ताः कलदशशकलाश्चण्डवदण्डहस्ताः त्रयक्षार्द्राक्षभूषाः प्रणतभयहराः शाम्भवा मूर्तिभेदाः रुद्राः श्रीरुद्रसूक्तप्रकटतिभवानः प्रयच्छन्तु सौख्यम्। ओम नमः शिवाय। ओम चंचमे मयश्चमे प्रजंचमे कामश्चमे कामश्चमे सौमनश्चमे भद्रंचमे श्रेयश्चमे वस्यश्चमे यशश्चमे भवश्चमे द्रविणंचमे गन्ताचमे भट्टाचमे क्षेमश्चमे विदुश्चमे विश्वंचमे महश्चमे संविच्चमे ज्ञात्रंचमे सूश्चमे प्रसूश्चमे शीरंचमे लयश्चमे अर्धंचमे अमृतंचमे यक्ष्मंचमे नामयच्चमे जीवादश्चमे दीर्घायुत्वंचमे मित्रंचमे भयंचमे सदंचमे शयनंचमे सुषाचमे सुदिनंचमे। ओम नमः शिवाय। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमंगव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यां कृते नमः। यात इष शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिचाकशीः यां विशन्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि पुंसीः पुरुषं जगतु शिवेन वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतु अध्यवोचदधिवक्ता प्रथमो दैव्योऽभ्यतु अहीकुश्च सर्वान् जम्भयन् सर्वाश्च जातु धान्यः यस्तां अरुणतपभृत्सु मङ्गलः ये चेमाकुं रुद्राभितो दृक्षश्रिताः सहस्रशो वै कुम्भेन धीमहे असौर्योऽवसर्पतिनीलग्रीवोऽविलोहितः उदैनं गोपादृशन्नदृशन्नदहारितः उदैनं विश्वा भुक्तानि सदृष्टामृणयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानुवहन्तेभ्यो करन्नमः प्रपञ्चधन्वनस्तवमुभयोरात्रियोज्यां याश्च ते हस्त इषवः पराता भगवो वपा अवदत्यधनुस्त्वकुं सहस्राक्षसते शुभे ऋषीर्यशल्यानां शिवनः सुमना भवात् विच्यन्धनकवर्तिनां शल्योपानवागुम् उत अनेशन्नस्येषव आभुरस्य न सङ्गतिः याके हेतर्मेढस्तमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मयः परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे वाभ्यां तते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो य इषुधिस्तवारे अस्मन्निधे हितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम नमः शिवाय। ओम नमो हिरण्यवाहवे सहिनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिवेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय वशीमते पथीनां पतये नमो नमो बभ्रुषाय विद्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूताय हव्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वारिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृता यौषधीनां पतये नमो नमः उत्सहेर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्वनां पतये
नमः। ओम नमः शिवाय नमः सहमानाय निर्व्याधिनां पतये नमो नमः तपोधाय निसंगिने स्तेनानां पतये नमो नमो निसंगिन विशुद्धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकादिभ्यो जिघागुंसभ्यो मुष्णतां पतये नमो नमो शिवभ्यो नक्तन्तरभ्य प्रवृत्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः शिवभ्यो धन्वाभ्यस्तवो नमो नमः आतन्वानेभ्यः प्रकृतधानेभ्यस्तवो नमो नमः आगच्छद्भ्यो आगृतभ्यस्तवो नमो नमो अस्यभ्यो विद्यभ्यस्तवो नमो नमः आसीनेभ्यस्त यानेभ्यस्तवो नमो नमः समभ्यो जाग्रद्भ्यस्तवो नमो नमः तिष्ठद्भ्यो धावद्भ्यस्तवो नमो नमः सभाभ्यस्तवो नमो नमो अस्वेभ्यो अश्वपतिभ्यस्तवो नमः। ओम नमः शिवाय नमः व्याधिनीभ्यो विविध्यन्तीभ्यस्तवो नमो नमः उगनाभ्यस्त्रिगुंहतीभ्यस्तवो नमो नमो वृत्तेभ्यो वृत्सपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तवो नमो नमो रथेभ्यो रथेभ्यस्तवो नमो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्तवो नमो नमः क्षत्रभ्यस्तवो नमो नमः सप्तभ्यो रथकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः भ्यानिषादेभ्यस्तवो नमो नमः इषपृभ्यो धन्वपृभ्यस्तवो नमो नमः मृगयभ्यस्वनिभ्यस्तवो नमो नमः स्वभ्यस्वपतिभ्यस्तवो नमः। ओम नमः शिवाय ओम नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विष्टाय च नमो मेघस्तमाय च सुमते च नमो परस्वाय च वामनाय च नमो बृहते च वरसीयसे च नमो वृद्धाय च समृद्धवरे च नमो अग्र्याय च प्रथमाय च नमः आचरे च जराय च नमः शीघ्रियाय च शीघ्रियाय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो धन्याय च बुद्ध्याय च नमः स्वभ्याय च प्रसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रजश्रवाय च नमः आशुषेनाय च सुरथाय च नमः शूराय च अवभिन्दते च नमो वर्मिणे च वलोचने च नमो बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूद्याय च सरस्याय च नमो नाप्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वस्याय च वृष्याय च नमो मेध्याय च विद्युत्याय च नमः ईभ्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो देवताय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाज्याय च
नमः षष्ठ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च ओम नमः शिवाय नमः हिरण्याय च प्रमथ्याय च नमः किगुंसिलाय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमो गोष्ठ्याय च नृत्याय च नमः कल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पापुंसत्याय च रजस्याय च नमः शुष्क्याय च हरिद्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्ण्याय च नमः पर्ण्याय च वर्णशद्याय च नमो पग्रमाणाय च विघ्नते च नमः आख्यतते च प्रख्यतते च नमो वक्रिकेभ्यो देवानागुमहृतयेभ्यो नमो क्षीणकेभ्यो नमो विचन्वत्केभ्यो नमः आनर्हतेभ्यो मामीवत्केभ्यः ओम द्रापे अर्धसस्पते दरिद्रन्नीललोहिता एषां पुरुषाणाम् एषां वसूनां माभेर्मा रोमो एषां किञ्चनामतो जातेर्द्र शिवातनो शिवां स्वाहा भेषजी शिवार्द्रस्य भेषजी तजानो मृडति वसे इमागं रुद्राय तपसे कवर्धिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं मुष्टं ग्रामे अस्मिन्ननातुरं मृडानोद्रोतनोमयस्कृधिक्षयद्वीराय नमसा विधेमते यच्छञ्चयश्चमुनुरायुजे पिता ददस्याम तव रुद्रप्रणीतौ मानो भान्तमुतमानोऽर्भकं मानक्षन्त उतमान उक्षितं मानोऽधीः पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आदिशि मानो गोसुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीरः विस्मन्तो नमसा विधेमते आरात्ते कोघ्न उदपूरसघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नाथ च देव ब्रूः यथा च नः शर्म यच्छ दिव्यमरुहाः स्वभिश्रुतङ्गर्तसतं युवानं मृगन्न भीम मुपहत्रमुग्रं मृडाजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपवन्तु सेनाः परिणो रुद्रस्य हेतुर्वरुणत्वपरित्वेषस्य दुर्मतिरघायोः अवस्थिरामखवद्भ्यस्तनुष्वमेढ्यवस्तोकाय तनयाय मृडय मेढुश्चमशिवतमशिवो नः सुमना भवात् परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मन्निपवन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनां पृथ्वी सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयोजने धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्चितिकण्ठाः सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयोऽवशिखासक्तपर्दिनः ये अन्येषु विविध्यन्ते पात्रेषु पिबतो जनानो ये पथाम्बथिरक्षय ऐलवृतायव्युधः ये तीर्थानि प्रचरन्त सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रा पितस्थिरे तेषागुं सहस्रयोजने वा धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये द्विये सामन्नं वातो वरुषमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते न मृडयन्तु ते यन्मुष्मो यश्च नो द्वे स्थितं वो जम्भे दधामि त्र्यम्बके यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताः ये ते सहस्रमयितं वासा मृत्योपत्याय हन्तवे तान् यज्ञस्य मायया सर्वा नव यजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि अग्ना विष्णु सदोषसे मा वर्धन्तु वाङ्गिरः युम्नेर्वाग्जेभिरागतम्
भागस्तमे प्रसवस्तमे प्रकृतिस्तमे प्रसिद्धस्तमे धीरस्तमे कृतस्तमे स्वरस्तमे श्लोकस्तमे श्रावस्तमे श्रुतस्तमे ज्योतिस्तमे सवस्तमे प्राणस्तमे बाणस्तमे ज्ञानस्तमे सुस्तमे चित्तञ्चमे आधीतञ्चमे वाक्चमे मनस्तमे दुःखस्तमे श्रोत्रञ्चमे दक्षस्तमे बलञ्चमे ओजस्तमे सहस्तमायुष्टमे जराचमे आत्माचमे तनोष्टमे शर्मचमे ब्रह्मचमे इंगानिचमे स्थानिचमे प्रभुंसचमे शरीरानिचमे ज्यैष्ठीञ्चमे आधिपत्यञ्चमे मंगस्तमे भागस्तमे मस्तमे भस्तमे देवाचमे महिमाचमे वरमाचमे प्रथमाचमे वस्माचमे द्राभियाचमे वृद्धञ्चमे बुद्धिश्चमे सत्यञ्चमे श्रद्धाचमे जगच्चमे धनञ्चमे वशश्चमे द्विषश्चमे क्रीडाचमे मोदश्चमे दातञ्चमे दनिष्यमानञ्चमे सूक्तञ्चमे सुकृतञ्चमे वित्तञ्चमे वेद्यञ्चमे भूतञ्चमे भविष्यच्चमे सुवञ्चमे स्वपथञ्चमे अर्थञ्चमे क्लुप्तञ्चमे क्लुप्तिश्चमे मतिश्चमे सुमतिश्चमे ओम शञ्चमे यश्चमे प्रयञ्चमे कामश्चमे कामश्चमे सौमनदश्चमे भद्रञ्चमे श्रेयश्चमे वस्यश्चमे यशश्चमे भतश्चमे द्रविणञ्चमे यन्ताचमे तप्ताचमे क्षेमश्चमे धृतश्चमे विश्वञ्च मे महश्चमे संविच्चमे ज्ञात्रञ्चमे सौश्चमे प्रधोश्चमे सेरञ्चमे रेष्टमर्तञ्चमे अमृतञ्चमे क्षमञ्चमे नामनिच्चमे जीवादुश्चमे दीर्घायुत्वञ्चमे नमित्रञ्चमे भयञ्चमे सुतञ्चमे शयनञ्चमे सुषाचमे सुदिनञ्चमे ऊर्चमे समृताचमे वजश्चमे रसश्चमे घृतञ्चमे मधुचमे सद्धिश्चमे सवेजश्चमे विशिष्टमे विशिष्टमे जैत्रञ्चमोद्भिद्यञ्चमे रेष्टमे नायश्चमे वस्तञ्चमे वस्तिश्चमे बहुचमे प्रभुचमे बहुचमे भुजश्चमे पूर्णञ्चमे पूर्णतरञ्चमे क्षुदश्चमे पूजवाश्चमे नञ्चमे क्षुच्चमे बृहजश्चमे यवाश्चमे मासाश्चमे तराश्चमे गाश्चमे खल्वाश्चमे गोधूमाश्चमे मसुराश्चमे प्रजङ्गाश्चमे नवश्चमे श्यामाकाश्चमे निवाराश्चमे अस्माचमे मृत्तिकाचमे गरयश्चमे प्रवदाश्चमे सपदाश्चमे वनस्पतयश्चमे हरण्यञ्चमे यश्चमे सीसञ्चमे द्रवश्चमे श्यामञ्चमे लोहञ्चमे कृष्णमापश्चमे विरुद्धश्चमे औषधयश्चमे कृष्णवक्ष्यञ्चमे कृष्णवक्ष्यञ्चमे ग्राम्याश्चमे पशुवारण्याश्च यज्ञेन कल्पन्तामित्यञ्चमे व्यक्तिश्चमे भूतञ्चमे भूतश्चमे वसतमे वसतश्चमे कर्मचमे शक्तिश्चमे अर्थश्चमे एवश्चमे इदश्चमे इदश्चमे कृष्णमे इन्द्रश्चमे सोमश्चमे इन्द्रश्चमे सवितापतिश्चमे इन्द्रश्चमे सरस्वती चन्द्रश्चमे कुशाचमे इन्द्रश्चमे बृहस्पतिश्चमे इन्द्रश्चमे मित्रश्चमे इन्द्रश्चमे वरुणश्चमे इन्द्रश्चमे धाताचमे इन्द्रश्चमे विष्णुश्चमे इन्द्रश्चमे श्विनौचमे इन्द्रश्चमे मृतश्चमे इन्द्रश्चमे विश्वेचमे देवान्द्रश्चमे पृथिवीचन्द्रश्चमे इन्द्रक्षञ्चमे इन्द्रश्चमे द्यौश्चमे इन्द्रश्चमे तेजश्चमे इन्द्रश्चमे मूर्धाचमे इन्द्रश्चमे प्रजापतिश्चमे इन्द्रश्चमे पुंसश्चमे ओम शान्तिः शान्तिः ओम दक्षिणोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगात् भेषजं शन्नो अस्तु द्रुपदे सञ्चतुष्पदे ओम शान्तिः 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 ओम सहस्रशीर्षा वृषसहस्राक्षः सहस्रपात् सभूमिं विश्वतो भूत्वाप्यतिष्ठत्यशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वस्येषां यदन्नेनाद्रोहति एतावानस्य महिमातोऽस्यायापुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यावृतं दिवि त्रिपादोर्ध्वोदयित्पुरुषः पादोऽस्य भवात् पुनः ततो विश्वं यक्रां शासनानशने अभि तस्मात् विराट जायिता विराजोऽधिपुरुषः सजात्वाक्य रचिता पश्चाद्भूमिमथोपरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तोऽस्यासीदाज्यं ग्रीष्म युद्धमशरद्धभिः सप्तास्यासन्वर्धयः त्रिसप्तग्निनः कृताः देवा यज्ञं तन्दानाः अवद्धनं पुरुषं वशुं तं यज्ञं बर्हिष प्रोक्षन्नो वृषञ्जातमकृतः तेन देवाय दूता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वभूतः सम्भृतं वृषदाज्यं वशोपुस्तापुष्टिग्रेवा यज्ञानारण्या ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः तस्सामाजिज्ञरे छन्दापुंसजिज्ञरे तस्मात् यदस्तस्मात् जायत तस्मादश्वाजायन्ता ये केचोऽभिजातः गावो जिज्ञरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः प्रतिधात्य कल्पयन् मुखं यमस्य गौबाहुकाहुरूपादामुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः पूर्वतस्य यद्वैश्यः बुद्ध्यागुंसूत्र अजायत चंद्रमा मनसो जाता सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत तद्भ्यां भूमिर्दशस्रोत्रात् तथा लोकात् न कल्पयन् वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं नमसस्तु पारे सर्वाणि रूपाणि चित्यधीरः नामानि कृत्वा भूतविदास्ते धाता प्रस्ताद्विमता जहारास्त्र प्रविद्वान् मृतशस्त्रदस्रः तमेवं विद्वान् मृतः भवति नान्यः पन्थाय नाय विद्यते
यज्ञेन यज्ञमयजुदेवास्तान् धर्मान् प्रथमान्यासन् ते हनाकं महिमानः सजन्तेऽत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथक्केयसाच्चा विश्वकर्मणः समवृत्तताभिः तस्य त्वष्टा विदधद्रूपमेति पुरुषस्य विश्वमादानग्रे वेदाहमेदमृसंहान्तम् आदित्यवर्णं तमसः परस्तात्तमेवं विद्वानमृतयमुदिनान्यः पन्था विद्यते जनाय प्रजापतिस्सृतिगद्भयन्तः दायमानो बहुधा विजायस्य धीराः परिजानन्ति योनिं मरीचीनापतिमिच्छन्ति वेधसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रचाय ब्राह्मणेर्जं ब्राह्मणं जनयन्तः देवाग्रे तदब्रह्मण्यस्त्वैवं ब्राह्मण विद्यातस्य देवासनवशे हरिष्टते लक्ष्मीश्च मज्ञमोहरात्रे वारस्वे नक्षत्राणि रूपमस्विनौ व्यात्तम् इष्टं मदिशाना अमुं मदिशाना सर्वं मदिशानां दक्षिणोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं गातभेषजं सन्नास्तद्वपदे संजदस्पदे ॐ शान्तिः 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 भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभ्यजत्राः स्त्रेरङ्गैस्तुष्टवाग्मजस्तनोभिर्यसेम देवहितज्ञदायुः स्वस्तन इन्द्रावृद्धश्रवाः स्वस्तिनः पूषा विश्ववेदाः स्वस्तनस्तार्क्ष्यो अरष्टनेमिः स्वस्तिनो बृहस्पतिर्दधातु ॐ शान्तिः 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 नमो ब्रह्मणे नमो स्वप्नये नमः पृथिव्यै नमो सतिभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 ॐ पृथिवी शान्ता साग्निना शान्ता सामे शान्ता शुचकं समयतु अंतरिक्षकं शान्तं तद्वायुना शान्तं तन्मे शान्तकं शुचकं समयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचकं समयतु पृथिवी शान्तिरन्तरिक्षकं शान्तिर्यौ शान्तिर्दिशः शान्तिरवान्तर दिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्ति रोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्ति रस्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मण शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः ॐ सद्वासञ्जां यजसा प्रजामायुद्धनं च ॐ शान्तिः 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 शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्विक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ एते सहस्रमयुतं वासा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणान्द्रन्धरसरुद्रोमाभिशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो ॐ नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ॐ गौरीमिमाय सलिलानक्षत्ये कपदे द्विपदे सहस्रपदे अष्टापदे नवपदे बभूवसि सहस्राक्षरा परमेभ्यो श्री महाकाली महालक्ष्मी महासरस्वती त्रिशक्तिस्वरूपिणी राजराजेश्वरी स्वरूपिणी श्री पार्वती परमेश्वरी देवता समेत पाताल भोगेश्वर स्वामिने नमो नमः भस्माभिषेको अस्तु गन्धाभिषेको अस्तु स्वामिनः तव प्रीत्यर्थे पुनः पूजां करिष्ये स्वामिनः ॐ छत्रमाच्छादयामि चामरं वीतयामि
ओम ज्येष्ठाय नमः वस्त्रं समर्पयामि, श्रेष्ठाय नमः पवित्रं समर्पयामि, रुद्राय नमः आभरणं समर्पयामि, कालाय नमः गन्धान्धारयामि, भवाय कालाय गन्धान्धारयामि, कलविक्रणाय नमः इत्यक्षतान् समर्पयामि, इत्यक्षतान् समर्पयामि, बला ओम कालाय इत्यक्षतान् समर्पयामि, ओम भवाय देवाय नमः, ओम सर्वाय देवाय नमः, ओम ईशानाय देवाय नमः, ओम पशुपतेर्देवाय नमः, ओम रुद्राय देवाय नमः, ओम उग्राय देवाय नमः, ओम उग्राय देवाय नमः, ओम भीमाय देवाय नमः, ओम महते देवाय नमः, ओम भवस्य देवस्य पत्न्यै नमः, ओम सर्वस्य देवस्य पत्न्यै नमः, ओम ईशानस्य देवस्य पत्न्यै नमः, ओम पशुपतेर्देवस्य पत्न्यै नमः, ओम रुद्रस्य देवस्य पत्न्यै नमः, ओम उग्रस्य देवस्य पत्न्यै नमः, ओम भीमस्य देवस्य पत्न्यै नमः, ओम महतो देवस्य पत्न्यै नमो नमः, ओम नमः सोमाय च रुद्राय च, नमस्ताम्राय च अरुणाय च, नमः शंगाय च पशुपतये च, नमः उग्राय च भीमाय च, नमो अग्रे वधाय च दूरे वधाय च, नमो हद्रे च हनीयसे च, नमो वृक्षेभ्यो हरिकेशेभ्यः, नमस्ताराय नमः शंभवे च मयोभवे च, नमः शंकराय च मयस्कराय च, नमः शिवाय च शिवतराय च, ओम बलाय नमः, ओम श्री रुद्राय नमः, बलाय नमः, ओम श्री रुद्राय नमः, ओम बलाय नमः, परिमलधूपमाश्रापयामि, बलप्रमथनाय नमः, प्रत्यक्ष प्रज्वलित दीपं दर्शयामि, बलप्रमथनाय नमः, प्रत्यक्ष दीपं दर्शयामि, सर्वभूतदमनाय नमः, काले नैवेद्यं ददाति, ओम श्री रुद्राय नमः, ओम श्री महाकाली महालक्ष्मी महासरस्वती त्रिशक्ति स्वरूपिणी राजराजेश्वरी श्री चक्र संचारिणी श्री पार्वती परमेश्वरी समेता श्री पाताल भोगेश्वर स्वामिनः समेता आलय सकल परिवार अधिष्ठान देवताभ्यो नमो नमः, नैवेद्यं ददाति श्री रुद्राय नमः, ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्, सत्यं वर्तेन वरसिञ्चामृतमुस्तमृतावस्त्रं श्री रुद्राय नमः, वस्त्राढ्यं नारिकेल शुक्लपर्वकदली फलपर्वकशस्वगर्जूरान् शिष्टद्राक्षामि वदयामि, ओम प्राणाय स्वाहा, बाणाय स्वाहा, ज्ञानाय स्वाहा, दानाय स्वाहा, समानाय स्वाहा, मध्ये मध्ये पानेन समर्पयामि, मृतावधान सत्रापस्मं समर्पयामि, स्तपादपक्षालयं मुख्यशुद्धा आचमनीयं समर्पयामि, श्री रुद्राय नमः, मनोन्मनाय नमः, ताम्बूलं समर्पयामि, चरवनानन्तरे शुद्धाचमनीयं समर्पयामि, अघोरेभ्य इति नीराजनम्, ओम अघोरेभ्यो घोरेभ्यो अघोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु, रुद्ररूपेभ्यः ओम अघोरेभ्यो अघोरेभ्यो अघोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु, रुद्ररूपेभ्यः ओम अघोरेभ्यो अघोरेभ्यो अघोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु, रुद्ररूपेभ्यः ओम अघोरेभ्यो अघोरेभ्यो अघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु, रुद्ररूपेभ्यः श्री पार्वती परमेश्वरी समेता श्री पाताल भोगेश्वर स्वामिने नमो नमः, कर्पूरानन्दमङ्गलविद्य वैभव नीराजनं दर्शयामि, नीराजनान्तरं शुद्धाचमनीयं समर्पयामि, नमस्करोमि श्री पाताल भोगेश्वर भगवान की जय, ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्, श्री रुद्राय नमः, श्री रुद्राय नमः, वेदोक्त दिव्य स्वर्ण मंत्र पुष्पांजलि समर्पयामि, ईशानः सर्व विज्ञानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः, श्री रुद्राय नमः, पाताल भोगेश्वराय नमः, घोषाय कृन्दयते पत्तीनां पतये नमो नमः, कृत्स्नवीताय धावते सत्त्वनां पतये नमः, ओम नमः शिवाय नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः, ककुभाय निसंगिने स्तेनानां पतये नमो नमः,
निषङ्गिण विशुद्धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते अस्तायूनां पतये विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। श्रीरुद्राय नमः। ओम एकदन्ताय नमः। ओम कपिलाय नमः। गजकर्णकाय नमः। ओम लंबोदराय नमः। ओम विकटाय नमः। विघ्नराजाय नमः। अंगनाधिपाय नमः। ओम धूमकेतवे नमः। अंगनाध्यक्षाय नमः। फालचंद्राय नमः। ओम गजाननाय नमः। वक्रतुण्डाय नमः। शूर्पकर्णाय नमः। ओम हेरम्बाय नमः। स्कन्दपूर्वजाय नमः। सर्वसिद्धिप्रदायकाय नमः। ओ भूर्भुवस्सुवराप ओम तये नमो नमः। अलङ्करणार्थाक्षतैः पुष्पैः पूजया। श्रीरुद्राय नमः। पातालभोगेश्वराय नमः। पातालभोगेश्वर स्वामिनः पार्वती परमेश्वरी समेत आलय परिवाराधिष्ठान देवता समेत श्री मौद्गल्य महर्षिणः श्री पातालभोगेश्वर स्वामिने नमो नमः। श्रीरुद्राय नमः। ओम स्वामिनः त्र्यम्बके यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् दर्शयित्वा ॐ पीठमध्याधारशक्ये नमः। कूर्माय नमः। वराहाय नमः। अनन्ताय नमः। दिग्गजेभ्यो नमः। प्राक्द्वारे द्वारश्री नमः। धात्रे नमः। धात्रे नमः। दक्षिणद्वारे द्वारश्री नमः। चण्डाय नमः। प्रचण्डाय नमः। पश्चिमद्वारे द्वारश्री नमः। बलाय नमः। प्रबलाय नमः। मध्ये उत्तरद्वारे द्वारश्री नमः। बलाय नमः। प्रबलाय नमः। मध्ये चक्षके नमः। मायाशक्ये नमः। क्रियाशक्ये नमः। दुर्गाय नमः। गणपतये नमः। क्षिणक्षेत्रपालकं मध्ये श्वेतद्वीपाय श्वेतद्वीपमध्ये कल्पवृक्षाय नमः। कल्पवृक्षस्यात् हस्तादत्र सिंहासनाय नमः। अत्र सिंहासनमध्ये श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिने नमो नमः। ओम श्रीरुद्राय नमः। त्र्यम्बके यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वामिनः सद्योजातं प्रपद्यामि इत्यावाहयामि। ओम सद्योजाताय वै नमो नमः इत्यासनं समर्पयामि। भवे भवेन श्रीरुद्राय नमः। पादयोः पाद्यं समर्पयामि। अतिभवे भव स्वामामस्तयोर्घ्यं समर्पयामि। भगवद्भवाय नित्याचमनीं समर्पयामि। वामदेवाय नमः। स्नानं समर्पयामि। ज्येष्ठाय नमः। वस्त्रं समर्पयामि। श्रेष्ठाय नमः। उपवीतं समर्पयामि। रुद्राय नमः। आभरणं समर्पयामि। ओम श्रीकालाय नमः। ओम श्रीकालाय नमः। गन्धान् धारयामि। कालाय नमः। गन्धान् धारयामि। कलविकरणाय नमः। ओम इत्यक्षतान् समर्पयामि। ओम भवाय देवाय नमः। सर्वाय देवाय भीषणाय देवाय नमः। वैश्वदेवाय देवाय रुद्राय देवाय नमः। उग्राय देवाय नमः। भीमाय देवाय नमः। देवाय नमः। ओम श्रीरुद्राय नमः। ओम बलाय नमः। ओम श्रीरुद्राय नमः। ओम बलाय नमः। परिमलधूपमाघ्रापयामि। ओम यत्पुरुषं यतधोगतधाव्यकल्पयन्नमुखं किमस्य कौ बाहु कावुरु पादावक्ष्येते। ओम ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु ततस्य यद्वैश्यः वद्भ्यागुं शूद्रो अजायत। श्रीरुद्राय नमः। ओम बलाय नमः। परिमलधूपमाघ्रापयामि। बलप्रमथनाय नमः। दीपं दर्शयामि। साक्षात् प्रत्यक्ष दीपं दर्शयामि। बलप्रमथनाय नमः। साक्षात् प्रत्यक्ष दीपं दर्शयामि। सर्वभूतदमनाय नमः। काले नैवेद्यम् नमः। ओम अथ नैवेद्यम् भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं सत्येन प्रशंसामर्थं संपुतवस्त्रमसि श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिने नमो नमः। अदलीफलपूर्वक नारिकेलशुक्रान् निवेदयामि। प्राणाय स्वाहा। पानाय स्वाहा। ज्ञानाय स्वाहा। दानाय स्वाहा। समानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृताभिधानं सततभोजनं समर्पयामि। हस्तपादौ प्रक्षाल्य मुखे शुद्ध आचमनीयं समर्पयामि। मनोन्मनाय नमः। श्री पार्वती परमेश्वरी समेत पातालभोगेश्वर स्वामिने नमो नमः। ताम्बूलं समर्पयामि। सर्वनामन्तरं शुद्ध आचमनीयं समर्पयामि। अथ नीराजनम् पातालभोगेश्वर स्वामिने शुद्धाचमनीयं समर्पयामि। नमस्करोमि। हर नमः पार्वतीपतये। हर हर महादेव हर। लक्ष्मीरमण वरद गोविंद गोविंद।
ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. శ్రీరుద్రాయ నమః. వేదోక్త దివ్య సువర్ణ మంత్ర పుష్పాంజలిం సమర్పయామి. ఓం ఈశానః సర్వ విద్యానాం ఈశ్వరః సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మ శివో మే అస్తు సదా శివమాత్మ ప్రదక్షిణ పూర్వక నమస్కారాన్ సమర్పయామి. నేన శ్రీరుద్ర ప్రీతయ అర్చనం కృత్వాన్ సర్వాత్మక ఫలం శ్రీ పార్వతీ పరమేశ్వరి సమేత శ్రీ పాతాళ భోగేశ్వర స్వామినః దివ్య చరణారవిందార్పితమస్తు. అనేన పునః పూజాం దృశ్యే. ఓం శ్రీరుద్రాయ నమః. ఓం సత్యోజాతం ప్రపద్యామి ఇత్యావాహయామి. సత్యోజాతాయ వై నమః. నిత్యాసనం పరం భవేన ఇది పాదయోః సమర్పయామి. భవేద్భవస్వామస్తి అర్ఘ్యం సమర్పయామి. భగవద్భవాన్ ఇత్యాత్మని సమర్పయామి. దేవాయ నమః. శ్రీరుద్రాయ నమః. ఓం విగ్రహదేవనమస్తే అస్మద్వహాయాస్తే శాస్త్రమేతజామ్యమస్మన్నివ బంతుతాః. శ్రీరుద్రాయ నమః. శ్రీరుద్రస్యానుష్ఠఛందః చంద్ర సమూర్తి స్వరూపో యోసావాదిత్య పవన పురుషస్య రుద్రాదిత్యాగ్నికరతసారమాయాం కాయాగం శ్రీరుద్రాభిషేకేన యోగః. ఓం సకలస్య శ్రీరుద్రాధ్యాయ శ్రీరుద్ర దేవతాయికా గాయత్రీ ఛందః తిస్రః త్రిస్సః పంక్తయః సప్తానుష్ఠుభః వివేచత్య పరమేశ్వరి శ్రీ పార్వతీ పరమేశ్వరి సమేత పాతాళ భోగేశ్వర స్వామినః ప్రీత్యర్థ భస్మాభిషేకాధ్యయన యోగః. ఓం నమః శంభవే చాగ్నిహోత్రాభ్యంగుష్ఠాభ్యమ యోగభవే దర్శపూర్ణమాసాత్మదర్శరి భేమ చంద్రాయ చాతుర్మాస్యాత్మనే మధ్యమాభ్యమే శ్రాయ నిరూఢక్షుంధాక్షనారామికాభ్యమ శివాయ జ్యోతిష్ఠమాత్మనే కనిష్ఠికాభ్యమ శవత్రాయ సర్వప్రత్వాత్మనే కర్మముష్టాభ్యమ శంభవే చాగ్నిహోత్రాత్మనే హృదయాయ నమః యోగభవే దర్శపూర్ణమాత్మనే సరసే స్వహ నమః శ్రీంద్రాయ చాతుర్మాస్యాత్మనే శిఖాయ విశుద్ధమయ శ్రాయ నిరూఢక్షుంధాత్మనే పూజాయ నమః శివాయ జ్యోతిష్ఠమాత్మనే త్రత్రయాయ భూషరే శవత్రాయ సర్వప్రత్వాత్మనాస్త్రాయ ఫటు భూర్భువస్వరమితిగ్బంధః ధ్యానం. ఓం ఆపాతాళస్థలాంతభువన బ్రహ్మాండమావిస్ఫరత్ జ్యోతిస్ఫాటికలింగమౌలివిలసత్ పూర్ణేందువాంతామృతైః అస్తోకాగ్రతలోకమీశమనిసమృద్రాన్వాకాంజబంధ్యాయేదీప్సితసిద్ధయే ధృతివతం విప్రోభిషించేच्छివం బ్రహ్మాండవ్యాప్తదేహాభసనహిమరుచా భాసమానా భుజంగైః కంఠే కాలాః కబర్దాః కలితశశికలాశ్చండకో దండహస్తాః త్రియక్షా రుద్రాక్షభూషాः ప్రణతభయహరాः శాంభవా మూర్తిభేదాः రుద్రాశ్రీరుద్రసూక్తప్రకటితవిభవానः ప్రయచ్ఛन्तసౌఖ్యం. ఓం శ్రీరుద్రాయ నమః. ఓం శ్రీరుద్రాయ నమః. ఓం శంచమే మయశ్చ మే ప్రియంచ మే కామశ్చ మే కామశ్చ మే సౌమనసశ్చ మే భద్రంచ మే శ్రేయశ్చ మే వస్యశ్చ మే యశశ్చ మే భక్త మే ధృతిశ్చ మే చింతాశ్చ మే భక్తాశ్చ మే క్షేమశ్చ మే ధృతిశ్చ మే విశ్వశ్చ మే నాశ్చ మే భూమిశ్చ మే జ్ఞాత్యంచ మే సూశ్చ మే ప్రసూశ్చ మే తీరశ్చ మే భయశ్చ మే అర్ధంచ మే నమతిశ్చ మే యక్ష్మంచ మే నామయశ్చ మే శ్రీవాతిశ్చ మే దీర్ఘాయుష్మంచ మే నమిశ్రంచ మే భజంచ మే సుగంచ మే శయనంచ మే సుషాచ మే సుదినంచ మే. ఓం శాంతి శాంతి శాంతి. ఓం శ్రీరుద్రాయ నమః. ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమన్యవ ఉతోత ఇషవే నమః. నమస్తే అస్తు ధన్వనే బాహుభ్యాముతతే నమః. యాత ఇష శివతమా శివం బభూవతే ధనుః శివాశరవ్యా యాత వతయా నో రుద్రమృడయా యాతే రుద్ర శివా తనూరఘోరా పాపకాశినీ తయా నస్తనువాతంతమజాగరితంతాభుజాకుశీః యాముసింద్రితంతహస్తే హర్షస్తరే శివాంగరిత్రతాంగుర్మాహి పుంసీః పురుషం జగతు శివేన వదసాత్వాదరిసాక్షావదామసి యథా సర్వం జగదయక్ష్మగం సుమనా అసతు అభ్యవోచదంతి వక్తా ప్రథమోదైర్యోభిషతు అభివశ్చ సర్వాన్ జంభయన్ సర్వాశ్చ యాతు ధాన్యః అసౌ యస్తామ్రో అరుణ ఉత బభ్రస్సు మంగళః ఏ చేమాగుం రుద్రా అభితో దిక్షశ్రితాః సహస్ర శోభై సాగుంహేడ ఈమహే అసౌ యో వసర్పతి నీలగ్రీవో విలోహితః ఉతైనం గోపా అదృశన్నదృశన్నుద హార్యః ఉతైనం విశ్వభూతాన్ని సదృష్టో మృడయాతినః. నమో అస్తు నీలగ్రీవాయ సహస్రాక్షాయ మీఢుషే అథో ఏ అస్య సత్వానో హంతేభ్యో కరన్నమః. ప్రపంచ ధన్వనస్తవంభయో రాత్రియోజ్యాం యాశ్చ తే హస్త ఇషవః పరాతా భగవో వపా అవతత్యధనుస్వగం సహస్రాక్షసతే శుభే నిశీర్య శయ్యానాముఖా శివోన సుమనా భవ విద్యంధనః కపర్దినా విషయ్యోపానవాగుముతా
अनेशन्नस्येषवाधुरस्य निशम्यति जाते हेतर्मे दृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वकस्त्वम यक्ष्मजा परिभुजा नमस्ते अस्त्वायुधायाना तताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यपिशुधस्तवारे अस्मन्निधे हितम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्वसीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः ॐ नमः शिवाय नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघापुंसद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नाट्यञ्चरभ्य प्रवृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः किशुमभ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्धियद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः ॐ नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयोभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः ॐ नमः शिवाय नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च धिराय च नमः शीघ्रियाय च शीघ्रियाय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च
नमो मध्यमाय च अपगर्भाय च नमो च खल्याय च बुद्ध्याय च नमः स्वाभ्याय च प्रतिसर्ग्याय च नमो व्याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरथाय च नमः शूराय च वभिन्धते च नमो वर्मिणे च वरुधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रभृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमो नाद्याय च वैशन्ताय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रभृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वथ्याय च नमः काट्याय च लीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च भाग्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च फेण्याय च नमः सिकत्याय च प्रभात्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च वृत्याय च नमः स्तल्भ्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्ण्याय च नमः पर्ण्याय च वर्णशद्याय च नमो अग्रमाणाय च भिघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो भक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ॐ द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां वसूनां माभेर्मा रोमो येषां किञ्चन ममतु याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडति वसे इमागुं रुद्राय तपसे कपद्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतमो मयस्पृथक्षयद्वीराय नमसा विधेमते यच्छञ्चयोष्टमुनुराय जय पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्धतं मान उक्षन्त मुतमान उक्षितं मानो बधीः पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः मानस्त्वकेतनगे मान आयुषि मानो गोषुमानो अश्वे शरीरिषः वीरान् मानो रुद्रभामितो बधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उदपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नाथ देव ब्रो यथा च न शर्म यच्छ द्विबर्हाः
स्तुहिश्रुतं गर्तसदयुवानं मृगन्न भीम मुपहत्रमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणोर्द्रस्य हेतुर्वृणक्तवरिद्वेषस्य दुर्मतिरखायोः अवस्थिरामथवभ्यस्तमश्वभीष्वस्तोकाय तनयाय मृडय मेढस्तमशिवतमशिवो नः सुमना भव परमे वृक्ष आयतन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विगृतविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनां खाकृति सहस्राणि सहस्रशो ये रुद्राधिभूम्या तेषां सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवकुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो शिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु भवतो जनानो ये वथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो न शङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने वा धन्वानि तन्मसि ॐ य असौ ॐ सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनां खाकृति सहस्राणि सहस्रशो ये रुद्राधिभूम्यां तेषां सहस्रयोजने वा धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवकुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो शिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु भवतो जनानो ये पथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो न शङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने वा धन्वानि तन्मसि ॐ नमो रुद्रेभ्यो ये पृथिव्यान्तरिक्षे ये दिव्येषामन्नं वातो वरुषमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो प्रणयन्तते यद्विष्णोयश्च न द्वे स्थितं भो जम्भे दधामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि यमामृतातु ये ते सहस्रमयुतं वासामृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रोमा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ अग्नाविष्णो सजोषसेमावर्धन्त वाङ्गिरः पुण्यैर्वाजेभिरागतं वागश्च मे प्रसवश्च मे प्रकृतिश्च मे प्रसिद्धिश्च मे धैर्यश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च माधीतिं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे रक्षश्च मे बलं च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे कलुश्च मे शर्म च मे वर्म च मे इंगानि च मे स्थानि च मे परोगंश च मे शरीराणि च मे ओम नमः शिवाय जैष्ठ्यं च आधिपत्यं च मे मन्युश्च मे भ्रामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वस्मा च मे द्राभ्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं
सुष्यच्च मे सुवञ्च मे सुपथञ्च मे अर्थञ्च मे अध्यश्च मे पुत्रञ्च मे पुत्रिश्च मे मतिश्च मे सुमतिश्च मे ओम शञ्च मे मजश्च मे प्रज्ञञ्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे गन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीरञ्च मे रजश्च मे अर्धञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ओम ऊर्च मे सुमृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सद्धिश्च मे सपीतिश्च मे कृषश्च मे वृष्टिश्च मे चैत्रञ्च मे औद्धत्यञ्च मे रजश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे बहुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णकरञ्च मे क्षतिश्च मे पूयवाश्च मेन्नञ्च मे क्षुच्च मे बृहदश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नमश्च मे श्यामाकाश्च मे नीवाराश्च मे ओम शांति शांति शांतिः ओम नमः शिवाय तच्छंयोरामृणीमहे गात्रं यज्ञाय गात्रं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगात भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा वृषः सहस्राक्षः सहस्रपात् भूमिं विश्वतो कृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष वेदं सर्वं यद्भूतं यच्छभव्यं तामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा तोज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदये पुरुषः पादोऽस्येहा भवात् पुरः ततो विश्वं यक्रामतु शासनान शने अभि तस्मात् विराट जायता विराट पुरुषः स जातात्यरिच्यता पश्चात् भूमिमथ पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्पतां सन्तस्य सीदाज्यं ग्रीष्म युद्धमशरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिधा कृताः देवा यज्ञं तन्वानाः अबद्धनन् पुरुषं पशुं तयज्ञं बर्हिषि प्रोक्षन्न पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः अमृतं प्रसदाच्यं वसोवस्ताश्चक्रे वायुज्ञानो अरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः तस्सामानजज्ञरे छन्दापुंसजज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयादतः गावः यज्ञरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कथिताद्य कल्पयन् मुखं किमस्य कौ बाहु का गुरुपादा उच्येते ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः उरुदस्य यद्वैश्यः प्रभ्यागुम् शूद्र अजायत चंद्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रातो तथा लोपागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि चित्यधीरः नामानि कृत्वा भिवतं यदास्ते धाता पुरस्ताद्यमुदा जहारा शुक्रः प्रविद्वान् प्रतिशस्ततस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्थात् अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्देहनाकं महिमानस्य चिन्तेऽत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथग्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य
नाजानग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वमधिगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 ॐ जातवेदसे सुनवाम सोममराति यतो निदः त्रिवेदः सनः परुषदति दुर्गाणि विश्वानादेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति भरति दुर्गाणि विश्वा पूश्च पृथिवी बहुलान उर्वी भवात्वकाय तनयाय संयोः विश्वाननो दुर्गः जातवेदः सिन्धुं ननाव दुरिताति परिषि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूनां प्रतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्थातु सनः परुषदिति दुर्गाणि विश्वाक्षामद्देव अतिदुरितात्यग्निः प्रद्राशिकमीड्यो अध्वरेषु सनाच्छहोता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायुधस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णो रणसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्तान् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयातु भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वागुंसस्तनूभिः यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिश्चनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 नमो ब्रह्मणे नमो स्वग्नये नमः पृथिव्यै नमो ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 ॐ पृथिवी शान्ता शान्तिना शान्ता सामे शान्ता शुचगुं शमयतु अंतरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्यौ शान्तिर्दिशः शान्तिरवान्तर दिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरावः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः ॐ सद्वासिञ्चाम यजुषा प्रजामायुद्धनञ्चाम् ॐ शान्तिः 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 ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुर्विक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्ष
प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ एते सहस्रमजुतं वासा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां गृध्रसृद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः गौरीमिमाय शरणाय गच्छत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवसि सहस्राक्षरा परमेद्यमन्न हर नमः पार्वतीपतये हर हर महादेव हर ओम नमः शिवाय श्री रुद्राय नमः ओम ज्येष्ठाय नमः वस्त्रं समर्पयामि ओम ज्येष्ठाय नमः वस्त्रं समर्पयामि ओम श्रेष्ठाय नमः उपवीतं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि ओम रुद्राय नमः आभरणं समर्पयामि ओम कालाय नमः ओम कालाय नमः ओम कालाय नमः गन्धां धारयामि ओम कलविकरणाय नमः इत्यक्षतान् समर्पयामि ओम भवाय देवाय नमः ओम सर्वाय देवाय नमः ओम ईशानाय देवाय नमः ओम वसुपतेर्देवाय नमः ओम रुद्राय देवाय नमः ओम उग्राय देवाय नमः ओम भीमाय देवाय नमः ओम महते देवाय नमः ओम भवस्य देवस्य पत्न्यै नमः ओम सर्वस्य देवस्य पत्न्यै नमः ओम ईशानस्य देवस्य पत्न्यै नमः ओम वसुपतेर्देवस्य पत्न्यै नमः ओम रुद्रस्य देवस्य पत्न्यै नमः ओम उग्रस्य देवस्य पत्न्यै नमः ओम भीमस्य देवस्य पत्न्यै नमः ओम महतो देवस्य पत्न्यै नमो नमः ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आकार्याय च लाड्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय चोल्लप्याय च नमः ऊर्व्याय च शून्याय च नमः पर्ण्याय च पर्णशज्याय च नमो पगुरमानाय च भिघ्नते च नमः आख्यदते
च प्रक्षिदते च नमो वक्रिकेभ्यो देवानां हृदयेभ्यः नमो क्षीणकेभ्यो देवानां हृदयेभ्यः नमो चिन्वत्केभ्यो देवानां हृदयेभ्यः नमः आनर्हतेभ्यो देवानां हृदयेभ्यः नमः आमीवत्केभ्यो देवानां हृदयेभ्यः ॐ नमः शिवाय ॐ बलाय नमः ॐ बलाय नमः नमः प्रत्यक्ष प्रज्वलित दीपं दर्शयामि प्रत्यक्ष प्रज्वलित दीपं दर्शयामि धूप दीपान्तरं शुद्ध आचमनीयं समर्पयामि काले नैवेद्यं ददाति श्रीरुद्राय नमः ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन प्रसञ्चामृतं स्तमृतोऽवस्त्रमसि ओम श्री आलय परिवार देवता समेत श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः कदली फला नारिकेल शकला शुष्क खर्जूरा शुष्क द्राक्षा निवेदयामि ओम नमः शिवाय ओम प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीं समर्पयामि अमृतावधान सूत्रावचनं समर्पयामि हस्तवदरुच्छलं मुखे शुद्ध आचमनीयं समर्पयामि ओम मनोन्मनाय नमः ओम नमः शिवाय ओम मनोन्मनाय नमः श्रीरुद्राय नमः मनोन्मनाय नमः ताम्बूलं समर्पयामि चरवनानन्तरं शुद्ध आचमनीयं समर्पयामि अघोरेभ्यः इति नीराजनम् ओम नमः शिवाय अघोरेभ्यः इति नीराजनम् नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि ओम नमस्करोमि श्रीरुद्राय नमः श्रीरुद्राय नमः कर्पूरामृतद्रव्यवैभवनीराजनं श्रीरुद्राय नमः ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओम राजाधिराजाय प्रसह्यसाहिने नमो वै श्रवणाय कुर्महे समेता मानकामकामाय वक्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्परार्णः तत्सर्वभूतेषु गुहायां विश्वमूर्तिषु त्वयज्ञस्त्वं शक्तारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपोज्य कीडसौमृतं ब्रह्म भूर्भुवस्सुवरम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् वेदोक्तदिव्यस्वर्णमन्त्रं पुष्पाञ्जलिं समर्पयामि ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो ओम नमः शिवाय श्रीरुद्राय नमः वेदोक्त दिव्य स्वर्णमंत्र पुष्पाञ्जलिं समर्पयामि भावनया आत्म प्रदक्षिणपूर्वक नमस्कारान् समर्पयामि ओम छत्रचामराद सर्वोपचार पूजान् समर्पयामि नमः ओम नमः शिवाय ओम नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः अनेन श्री पार्वती परमेश्वरी समेत पाताल भोगेश्वर
శ్రీరుద్రాయ నమః. పాతాళభోగేశ్వరాయ నమః. శ్రీ పార్వతీ పరమేశ్వరి సమేత శ్రీ పాతాళభోగేశ్వర స్వామినే నమో నమః. కర్పూరానంద మంగళ దివ్య వైభవ నీరాజనం దర్శయామి. నీరాజనాంతరం శుద్ధాచమనీయం సమర్పయామి. నమస్కరోమి. హర నమః పార్వతీపతయే. హర హర మహాదేవ హర. ధ్యానం. ఓం ఆపాతాళమధస్థలాంత భువన బ్రహ్మాండమా విస్ఫురజ్య దిస్ఫాటికలింగమౌలి విలసత్ పూర్ణేంద్రవాంతామృతైః శ్లోకామృతలోకమీశమని సముద్రాన్ వాకాంజపన్న ధ్యాయేదీప్సిత సిద్ధయే ధృజవిధం విప్రభిషించేత్ శివం. బ్రహ్మాండ వ్యాప్తదేహ భసదేహ మరుచా భాసమానా భుజంగైః కంఠే కాలాః కవర్గాః కలిత శశికలాశ్చండకోదండహస్తాః త్రియక్షా రుద్రాక్ష భూషా ప్రణత భయహరాः శాంభవా మూర్తిభేదాः రుద్రా శ్రీ రుద్రసూక్త ప్రకటిత విభవానః ప్రయచ్చन्तు సౌఖ్యం. ఓం నమః శివాయ. శ్రీ పార్వతీ పరమేశ్వరి సమేత ఓం శ్రీ పాతాళభోగేశ్వర స్వామినే నమో నమః. ఓం సంచమే మయశ్చమే ప్రియంచమే కామశ్చమే కామశ్చమే సౌమనశ్చమే భద్రంచమే శ్రేయశ్చమే వస్యశ్చమే యతశ్చమే భగశ్చమే త్రివింశమే గంధాశ్చమే దత్తాశ్చమే క్షేమశ్చమే ధృతశ్చమే విశ్వంచమే మహశ్చమే వంశశ్చమే జ్ఞాత్రంచమే సూష్టమే ప్రసూష్టమే శ్రీరంచమే రజశ్చమే అర్జంచమే మృదంచమే యక్ష్మంచమే నామయచ్చమే జీవాదశ్చమే దీర్ఘాయుత్వంచమే నమిత్రంచమే భజంచమే సుగంచమే శయనంచమే సుశాచమే సుదినంచమే. ఓం శాంతి శాంతి శాంతి. ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమంజవ ఉదోషే నమః. నమస్తే అష్టధన్వనే బాహుభ్యామృతే నమః. యాత యశస్వతమా శివం బభూవతే ధనుః శివాసరవ్యా యాతవతయానో రుద్రమృడయా యాతే రుద్రశివా తనూరఘోరాపాపకాశినీ తయానస్తనువాసంతమయా గిరిశంతాభిషాభిషీః యానుషింజలిశంతహస్తే విధర్ష్యస్తవే శివాంజలిస్రతాంకుర్మాభిపుంసి పురుషం జగతు శివేన వచసా త్వా గిరిశాచ్ఛావదామసి యథా నః సర్వమిచ్చగదయక్ష్మగుం సుమనా అసతు అభ్యవోదశివక్తా ప్రథమోదయుర్యోక్షకు అభిగుస్తు సర్వాంజభయం సర్వా ఆస్తయాతధాన్యః అసౌ యస్తామ్రోర్ణకమభ్రస్సు మంగళః దేవీమాతుం రుద్రాభితో విశ్రుతాః సహస్రతో వైశాలి ేరహిమదే అసౌర్యో ఉదర్పతిరపురిభోవిలోహితః ఉదైనం లోపాదృశన్నదృశన్నదహార్యః ఉదైనం విశ్వాభూతాని సవిశ్వాములయాతినః నమో అస్తనిరగ్రీవాయ సహస్రాక్షాయ మేషే అథో ఏ అస్య దత్వా నమోదంతేభ్యో పరం నమః. నమం చ ధన్వస్తుంభయోరాత్రయోస్యాత్ యాస్తదయః విషవః పరాతా భగవోపపాత్ అవదత్యసనస్వం సహస్రాక్షసుతే శుభే నిత్య సంధ్యానాముఖా శివన స్మనా భవ విజ్గ్రంథన కపర్దినో విషర్యో బాణవాగుం ఉత అనేషన్నస్యేషవ ఆభురస్య నిషంగతిః యాతే హేతర్మీఢష్టమహస్తే బభూవతే ధనుః తయాస్మాన్ విశ్వతస్త్వమయక్ష్మయా పరిభుజ. నమస్తే అస్త్వాయుధాయ నాతతాయ ధృష్ణవే ఉభాభ్యాం తతే నమో బాహుభ్యాం తవ ధన్వరే పరితే ధన్వనో హేతిరస్మాన్ వృణప్తి విశ్వతః అథో య ఇషుభిస్తవారే అస్మన్నిధేహితం. ఓం నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్రయంబకాయ త్రిపురాంతకాయ త్రికాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ ఓం సదాశివాయ శ్రీమన్మహాదేవాయ నమః. ఓం నమో హిరణ్యవాహవే సేనాంగే విశాంతపతయే నమో నమో విక్షేభ్యో హరికేశేభ్యః పశూనాంపతయే నమో నమః సత్పింజరాయ శ్రీమతే పథీనాంపతయే నమో నమో బభ్రుషాయ వివ్యాధినేన్నానాంపతయే నమో నమో హరికేశాయోపవీతినే పుష్టానాంపతయే నమో నమః సస్పింజరాయ శ్రీమతే పథీనాంపతయే నమో నమో భవస్య హేత్యై జగతాంపతయే నమో నమో రుద్రాయాతతావినే క్షేత్రాణాంపతయే నమో నమః సూతాయ హంత్యాయ మనానాంపతయే నమో నమో రోహితాయ స్థపతయే వృక్షాణాంపతయే నమో నమో మంత్రిణే వానుజాయ గక్షాణాంపతయే నమో నమో భవంతయే వారివస్పృతాయ ఔషధీనాంపతయే నమో నమః ఉచ్చైర్ఘోషాయ క్రందయతే పత్తీనాంపతయే నమో నమః కృత్స్నవీతాయ ధావతే సత్వనాంపతయే నమః. ఓం నమః శివాయ. నమః సహమానాయ నిర్వ్యాధిన ఆవ్యాధినీనాంపతయే నమో నమః కకుభాయ నిషంగినే
निस्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सिमभ्यो नक्तञ्चरभ्यः प्रवृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्धियद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विद्धियन्तीभ्यश्च वो नमो नमः गणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रह हेतुभ्यश्च वो नमो नमस्तक्षभ्योऽर्थ कारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यः निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमः ॐ नमः शिवाय ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वरशीयसे च नमो वृद्धाय च समृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्ठाय च नमो जघन्याय च उध्न्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरुक्षिणे च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च ॐ नमो दुन्दुभयाय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ॐ हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमस्तीर्थ्याय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च तरणाय च नमः आतार्याय च लात्याय च नमः शिष्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च ॐ नमः हिरण्याय च प्रवत्स्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च दृष्ट्याय च नमः स्तल्प्याय च
गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागं सत्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्ण्याय च नमः पन्याय च वर्णशत्याय च नमो पग्रमाणाय च भिघ्नते च नमः आख्यतते च प्रख्यतते च नमो वक्रिकेभ्यो देवानुहृतयेभ्यो नमो क्षीणकेभ्यो नमो विचन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ओम द्रापे अंधसस्पते दरिद्रन्नेललोहिता एषां पुरुषाणाम् एषां पशूनां माभेर्मा रोमो एषां किञ्चन ममतु याते रुद्रशिवातनो शिवा विश्वाः भेषजी शिवाद्रस्य भेषजी तजानो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं मुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृधिक्षयद्वीराय नमसा विधेमते यच्छञ्चयाश्चमुनुराय जय पिता तदस्याम तवर्द्रप्रणीतौ मानो महान्तमुतमानोऽर्धकं मान उक्षन्त मुतमान उक्षितं मानवधीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषरीरिषः वीरान् मानो रुद्रभावितोऽवधीरः विष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो देव ब्रूह यथा च न शर्म यच्छ विबर्हाः सहस्रगन्धर्तसदैवानमृतन्न भीम मुपहत्रुमुग्रं मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परनो रुद्रस्य हेतुर्वृणक्तपरिद्वेषस्य दुर्मतिरथायोः अवस्थिरा मुखवद्भ्यस्तनुष्व मेढवस्त्वकायतनयाय मृडया मेढस्तमशिवतमशिवो नः सुमना परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकीर्त विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मिन्निव ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशान भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयो जनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयावशिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु बिबतो जुनानो ये पथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निसंगिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजनेव धन्वानि तन्मसि ॐ नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये द्वियेषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते न मृडयन्तु ते जन्तुष्मो यश्च नो द्वेयष्टितं वो जम्भे दधामि ॐ त्र्यम्बके यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि यमामृतातु ॐ एते सहस्रमयितं पाशा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसृद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवों ॐ अग्ना विष्णो सजोषसेमावद्धन्तु वाङ्गिरः युम्नैर्वाजभ्रागतम् ॐ वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतिश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे
स्मृतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च माधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे इंगानि च मे स्थानि च मे परोगंसि च मे शरीराणि च मे ओम ज्ञानिश्चयं च महाधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरस्मा च मे द्राभ्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मे अर्थं च मे अधृश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे समतिश्च मे ओम शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीरं च मे लयश्च मे अर्धं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे मित्रं च मे भगं च मे सुखं च मे शयं च मे सुषा च मे सुदिनं च मे ओम शान्ति शान्ति शान्तिः ओम दक्षिणयोरावृणीमहे गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शान्ति शान्ति शान्तिः ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्वाप्यतिष्ठत्तशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमातोऽज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयित्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामच्छासनानशने अभि तस्मात् विराडजायता विराजोऽधिपूरुषः स जातोऽत्यरिच्यतांश्च भूमि मथा पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इद्धमः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबद्धनं पुरुषं पशुं तं यज्ञं बर्हिषु प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वभूतः संहृतं प्रसदाज्यं पशुपुस्तागश्चक्रे यज्ञान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः अर्धसामान्यजित्निरे छन्दागुंसजित्निरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावो हजित्निरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कथिथाप्यकल्पयन् मुखं किमस्य कौ बाहु काबुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः पृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दशश्रोत्रादु तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवदनु यदास्ते धाता पुरस्ताद्यमुदा चहार शक्रः प्रविद्वान् प्रतिशश्च तस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयतन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथक्यैरसाच्च
च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च वप्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञवतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगात भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्ता सामे शान्ता शुचगुं शमयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौ शान्तिर्दिशः शान्ति अवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्ति चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्ति रोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्ति रजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ रमयुतं वासा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसुरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो सर्वापमृत्युर्नश्यत्यायुर्वर्धतां दीर्घमायुः ॐ त्रयंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमयुतं वासा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वा नव यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीरुद्राय नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् श्री ओम नमः शिवाय ओम ज्येष्ठाय नमः श्रीरुद्राय नमः वस्त्रं समर्प्य श्री गन्धां धारयामि ओम भीमस्य देवस्य पत्न्यै नमः
महतो देवस्य पत्न्यै नमो नमः निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः ओम सुवर्णाय नमः ओम सुवर्णलिङ्गाय नमः ओम दिव्याय नमः ओम दिव्यलिङ्गाय नमः ओम भवाय नमः ओम भवलिङ्गाय नमः ओम सर्वाय नमः ओम सर्वलिङ्गाय नमः ओम शिवाय नमः ओम शिवलिङ्गाय नमः ओम प्रथमं शैलपुत्र्यै नमः द्वितीयं ब्रह्मचारिण्यै नमः तृतीयं चन्द्रघण्टायै नमः कुष्माण्डे चतुर्थायै नमः ओम पंचमं स्कन्दमात्रे नमः षष्ठं गात्यायिन्यै नमः सप्तमं कालरात्र्यै नमः अष्टमं महागौर्यै नमः नवमं सिद्धिदात्र्यै नमः श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै नमो नमः ओम श्रीरुद्राय नमः ओम उमारुद्राय नमः सनार्थं कदलीफलपूर्वक नारिकेल शकलपूर्वक शुष्क खर्जूर समेत शुष्क द्राक्षान्नवेदयं प्राणाय स्वाहा पानाय स्वाहा म्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि कर्पूरानंदमंगल दिव्य वैभव निराधनंद्रशयामि निराधनांतरे शुद्धाचमनीयं समर्पयामि नमस्करोमि ओम श्री